हरिओं नमस्ते गणपते। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं कर्तासि, त्वमेव केवलं महतासि, त्वमेव सर्वं खलुविदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं वृत्तं वच्मि सत्यं वच्मि अवत्त्वं मा अवक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुजानुमशिष्यम् अवपश्चादात् अवप्रसादात् अवप्रदातात् अवदक्षिणादात् अवचोद्वारादात् अवादरादात् सर्वतो माहायमायि समत्तात् त्वां पाण्डय संचिन्मया समानमय सम्ब्रह्मणया त्वं सच्चिदानन्दादृशोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वमेति सर्वं जगदिदं तत्त्वशिष्यति सर्वं जगदिदं तैरेमेक्षति सर्वं जगदिदं तै प्रत्येति त्वं मूलाबोधनो निरोधवा त्वं चत्वारि वाक्यगुणानि त्वं गुणत्रयाधीता त्वं हस्तात्रयाधीता त्वं देहत्रयाधीता त्वं कालत्रयाधीता त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मका त्वं योगिनो धारयन्ति नित्यं त्वं ब्रह्मास्तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमासं ब्रह्मभूतसं नानि पूर्वोषाय नानि अनन्तरम् अनुस्वादावता अनेन पुरुषं तारेणं ककारो पूर्वरूपं ककारो मध्यमरूपम् अनुस्वारशान्तिरूपं बिन्दुरुत्तररूपम् नाशसन्तानं सहिता सति सैषा गणेशविद्यागणकृषि विद्युद्गाय त्रिचन्द्रा गणपति देवता ॐ गणगणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरस्रं पाशमं कुजारणं प्रतन्त्रैराणां नमस्ते सुदम्भोदराय देवदन्ताय विघ्नाशिनेशिवस्ताय श्रीपदुन्दये।